शुभं करोति कल्याणम् आरोग्यं धनसम्पदा शत्रुबुद्धिविनाशाय दीपज्योती नमोऽस्तु ते दिव्या दिव्या रे दीपत्कार कानि दिव्याला पाहुन नमस्कार, तेल काप दिवा ते वे देवा पाशी, उजेड पडे विष्णू पाशी, माझा नमस्कार सर्व देवदेवतानपा ए लक्ष्मी बैस् बाजे, माझ घर तुला साजे घरातली इडा पिडा बाहेर जाऊ दे ची लक्ष्मी घरात येऊ दे घरच्या सर्वाना उदंड आयुष्य सुख समाधान शांती लाभू दे श्री श्री मारुति श्रीमारुतिस्तोत्र श्रीगणेशायनमहा भीमरूपी महारुद्रा मारुति वनारी सूता रामदूता प्रभञ्जना महाबळी प्राणदाता सकला उठवि बळे सौख्यकारी दुःखहारी दूतवैष्णवगायका दीनाथा हरिरूपा सुन्दरा जगदान्तरा पातालदेवता हन्ता भव्यसिन्दूरलेपना लोकनाथा जगन्नाथा प्राणनाथा पुरातना पुण्यवन्ता पुण्यशीला पावना परितोषका ध्वजाङ्गे उचली बाहो आवेशे लोटला पुढे काळाग्निकाळरुद्राग्नि देखता कापति भये ब्रह्माण्डे मायली नैणो आवळे दन्तपङ्गति नेत्राग्नी चालिल्या ज्वाला भुकुटी ताठिल्या बळे। पुच्छते मुरडिले माथा किरीटी कुंडले बरी सुवर्णकटिका सोटी घंटा किंकिणी नागरा। ठकारे पर्वता ऐसा नेटका सडपातलू पाहता मोठे महाविद्युल्लते परी कोटीच्या कोटी, कोटी उड्डाणे झेपावे उत्तरेकडे कडे मंद्राद्री सारी द्रोणू क्रोधे उत्पाटीला बळे आणिला मागुतीनेला आला गेला मनोगती मनासी टाकिले मागे गतीसी तुळणा नसे अणुपासो नि वढा वढ़ा होत जातसे। तयासी सी कोठे मेरु मेरुमन्दार धाकुटे ब्रह्माण्डा भोवते वेढे वज्रपुच्छे करुषके तयासी तुळणा कैची ब्रह्माण्डी पाहता नसे देखिले डोळा ग्रासिले सूर्यमण्डला वाढता वाढता वाढे भेदिले शून्यमण्डला धनधान्य धनधान्यपशुवृद्धिपुत्रपौत्रसमस्तैः पावतीरूपविद्यादिस्तोत्रपाठे करुनिया भूतप्रेतसम्बन्धादिरोगव्याधिसमस्तैः नासति तुटति चिन्ता आनन्दे भीमदर्शने हे धरा पन्धरा शोभली शो बरी दृढदेहो निसन्देहो संख्याचन्द्रकलागुणे रामदासी अग्रगण्यो कपिकुलासिमण्डनू रामरूपी अन्तरात्मा दर्शने दोषना सती श्री श्रीरामदासकृत्सङ्कटनिरसनं श्रीमारुतीस्तोत्रं सम्पूर्णम् श्रीगणपतिस्तोत्र प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं मायुक्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेद् गणपतिस्तोत्रं षड्भिर्मासफलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यात्समर्पयेत् तत् विद्या भवेत् सर्वा गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनिरसननाम गणेशस्तोत्रं सम्पूर्णम् श्रीसीतारामचन्द्रार्पणमस्तु आता विश्वात्मके देश। शोनि मज द्यावे पसाय जे जेखां चि व्यङ्कटी साण्डो तया रतिवाढो भूता परस्परे पडो मैत्र जिवाचे दुरितान् चेति विश्वस्वधर्म सूर्ये पाहो जोजे शतसकळमण्डली ईश्वरनिष्ठा मायाणि अनवरत भूमण्डली भेट तु या पियूषाजे चन्द्रमे जेलाञ्छन मार्तण्डजे तापहीन ते सर्वा हि सदा सज्जन सोयरे पुरुखी अखण्डित आणि ग्रन्थोपजीविये विशेषी लोकीये दृष्टा दृष्टविजये सुखात् आनन्दात् ऐश्वर्यात् ठे सर्वान् स कल्याण कर रक्षण कर तुझे गोड नाम मुखातखण्ड नमो अर्हन्ताणम् नमो सिद्धाणम् नमो आयरियाणं नमो उवज्झा नमो अरहन्ताणम् नमो सिद्धाणम् नमो आयरीयाणम् नमो उवजायाणम् नमो लोय सभसाहुणम् एसो पञ्च न मुकारो सभ पावसनो च पढमम् हवै मङ्गलम् मङ्गलम् मङ्गी मङ्गल